सहस्राक्षेति सहस्रा अर्चा शतेषु ध इति शता इषुधे दिशेर्य शल्यानागुं शल्यानान् दिशेर्य दिशेर्य शल्यानां मुखा मुखा शल्यानान् दिशेर्य दिशेर्य शल्यानां मुखा दिशेत्येति दिशेत्य शल्यानां मुखा मुखा शल्यानागुं शल्यानां मुखा शिवः शिवो मुखा शल्यानागुं शल्यानां मुखा शिवः मुखा शिवो शिवो मुखा मुखा शिवो नो नः शिवो मुखा मुखा शिवो नः शिवो नो नः शिवः शिवो नः सुमनाः सुमना नः शिवः शिवो नः सुमनाः नः सुमना सुमना नो नः सुमना भव भव सुमना नो नः सुमना भव सुमना भव भव सुमना सुमना भव सुमना इति सुमना भवेति भव विद्यं धनुर्धनुर्विद्यं विद्यं धनुः कपर्दिनः कपर्दिनो धनुर्विद्यं विद्यं धनुः कपर्दिनः विद्यमिति विद्यम् धनुः कपर्दिनः कपर्दिनो धनुर्धनुः कपर्दिनो विशल्यो विशल्यः कपर्दिनो धनुर्धनुः कपर्दिनो विशल्यः कपर्दिनो विशल्यो विशल्यः कपर्दिनः कपर्दिनो विशल्यो बाणभान् बाणभान् विशल्यः कपर्दिनः कपर्दिनो विशल्यो बाणभान् विशल्यो बाणभान् बाणभान् विशल्यो विशल्यो बाणवागुं उतोत बाणभान् विशल्यो विशल्यो बाणवागुं उत विशल्यमिति विशल्यः बाणवागुं उतोत बाणभान् बाणवागुं उत बाणभानिति बाणभान् उतेत्युत अनेशन्नस्यास्यानेशन्ननेशन्नस्येषव इषवो अस्यानेशन्ननेशन्नस्येषवः अस्येषव इषवो अस्यास्येषव आभुराभुरिषव अस्यास्येषव आभुः इषव आभुराभुरिषव इषव आभुरस्यास्याभुरिषव इषव आभुरस्या आभुरस्याभुराभुरस्य निषङ्गधिर्निषङ्गधिरस्याभुराभुरस्य निषङ्गधिः अस्य निषङ्गधिर्निषङ्गधिरस्यास्य निषङ्गधिः निषङ्गधिरिति निषङ्गधिः जाते तेजा जाते हेतिर्हेतिस्तेजा जाते हेतिः ते हेतुर्हेतुस्ते ते हेतुर्निषुष्टमनिषुष्टम हेतुस्ते ते हेतुर्निषुष्टम हेतुर्मेढुष्टम मेढुष्टम हेतिर्हेतिर्मेढुष्टम हस्ते हस्ते मेढुष्टम हेतिर्हेतिर्मेढुष्टम हस्ते